शिव उवाच शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् न ना कवचं नार्गलास्तोत्रम् कीलकं न रहस्यकम् न ना सूक्तं नापि ध्यानञ्च न ना न्यासो न च वार्चनम् कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकम् पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम् अथः मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे, ॐ ग्लौं हुं क्लीं जूं सह ज्वालयज्ज्वालयज्ज्वल ज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्ये ज्वलहंसं लं क्षं फट् स्वाहा इति मन्त्रः नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटभहरिण्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे अङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु चामुण्डा चण्डघाती च चा यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी धाँ धीं धूं हे पत्नी वां वीं वूं वागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभम् कुरु हुं हुं हुङ्काररूपिण्यै जं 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 भनादिनि भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यैते नमो नमः अं कम् चं तं तं पं यं शं वीं दुं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोटयत् दीप्तं कुरु कुरु स्वाहा पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरि तथा सां शीं सूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे कुञ्जिकायै नमो नमः इदं तु कुञ्जिका स्तोत्रं मन्त्रजागर्तिहेतवे अभक्तेनैव दातव्यं गोपितं रक्षपार्वती। यस्तु कुञ्जिकया देवीहीनां सप्तशतीं पठेत् न तस्य जायते सिद्धिररण्ये रोदनं यथा इति श्रीरुद्रयामले गौरीतन्त्रे शिवपार्वतीसंवादे कुञ्जिकास्तोत्रम्